श्रीगुरुभ्यो नमः। हरिः ओम्। या जाता ओषधजो देवेभ्यस्त्रियुगम् पुरा मन्दामि बभ्रूणामहगुम् शतम् धामानि सप्त च शतम् वो अम्बधामानि सहस्रमुत वोरुहः अथा शतक्रत्वो यूयमिमम् मे अगतम् कृता पुष्पावतीः प्रसूवतीः फलिनीरफला उत अश्वा इव सजित्वरीर्वीरुधः पारगिष्णवः ओषधीरिति मातरस्तद्वो देवीरुपब्रुवे रपागुंसि विघ्नतीरितरपश्चातजमानाः अश्वत्थेवो निषदनम् पर्णेवो वसतिः कृता गोभाज इत्किलासथ यच्छनवथ पूरुषम् यदहम् वाजयन्निमा ओषधीर्हस्त आदधे आत्मा यक्ष्मस्य नश्यति पुरा जीवगृभो यथा यदोषधयः सङ्गच्छन्ते राजानः समिताविव